यानि कानि च पापानि जन्मजन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्मोऽहं पापात्मा पापसम्भवः त्राहि मां कृपया देवा शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां जगदीश्वर रक्ष मां पुरुषोत्तम। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगदित्ताय कृष्णाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमस्ते व्योमकेशाय नमो नागेन्द्रमालिने नमस्ते पार्वतीशाय नीलकण्ठाय ते नमः। मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय सर्वाय महादेवाय ते नमः। नमस्करोमि देवेश भक्तानामभयप्रदा विघ्नानां नाशकर्ता च हरात्मज नमोऽस्तु ते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। महादुर्गे नमस्तेस्तु सर्वेष्टफलदायिनि प्रदक्षिणां करोमि त्वा प्रियतां हरिवल्लभे। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। श्रद्धां मेधां यशः प्रज्ञां विद्याबुद्धिं श्रियं बलम् आयुष्यं तेजमारोग्यं देहि मे गणनायका देहि मे जगदीश्वरा देहि मे जगदम्बिके देहि मे जगदीश्वरी। देहि सौभाग्यमारोग्यं देहि देवी परं सुखं रूपदेहि जयं देहि यशो देहि द्विषो जहि।